జై శ్రీరామ్ అండి ఇప్పుడు మనం భగవద్గీత నాలుగవ అధ్యాయం జ్ఞానయోగంలోని పదకొండవ శ్లోకాన్ని నేర్చుకుందాం ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండుసార్లు చెప్తానండి మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి ఏ యథా ఏ యథా మాం ప్రపద్యంతే मां प्रपद्यन्ते तांस्तथैव तांस्तथैव भजाम्यहं भजाम्यहं भजाम्यहम् मम मम वर्तमानु वर्तन्ते वर् మనుష్యా మనుష్యా ఇక్కడ విడదీసినప్పుడు తాన్ తథా తథవ ఇక్కడ వర్త్మా అనువర్తన్ वर्तमा अनुवर्तन्ते इपदु मल्ली ये यथा ये यथा माम प्रपद्यन्ते माम प्रपद्यन्ते ताम ताम स्थथैव स्थथैव भजाम्यहम् भजाम्यहं मम मम वर्तमानुवर्तन्ते वर्तमानुवर्तन्ते वर्तमानु वर्तन्ते मनुष्यः मनुष्यः पार्थ पार्थ सर्वस्यः सर्वस्यः ఇప్పుడు ఈ శ్లోకాన్ని ఒక్కొక్క లైను నేను రెండుసార్లు చెప్తానండి ఇది కూడా మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి ఏ మాం ప్రపద్యంతే ఏ మాం ప్రపద్యంతే తాం తథామ్యహం

ये यथा मां प्रपद्यन्ते ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् तां तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्

तां भजाम्यहम् भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तां भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थसर्वसः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः सर्वशः ये यथा मां प्रपद्यन्ते तां भजाम्यहम् भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः सर्वशः ये यथा मां प्रपद्यन्ते तां भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तां भजाम्यहम् भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः सर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः सर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्मानुवर्तन्ते मनुष्याः सर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वस्य ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वसः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् మమ వర్తమాను వర్తంతే మనుష్యా ఇప్పటి వరకు మనం భగవద్గీత నాలుగవ అధ్యాయం జ్ఞానయోగంలోని పదకొండవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి పన్నెండవ శ్లోకంతో మళ్ళీ కలుద్దాం ఈ భగవద్గీత తెలుగు ఛానల్ని ఇప్పటి వరకు సబ్స్క్రైబ్ చేసుకొని వారు సబ్స్క్రైబ్ చేసుకోండి ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి జై శ్రీరామ్